ब्रह्मागमनं नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिः यथावत् पूजितस्तेन देवर्षिर्नारदस्तथा आपृच्छैवाभ्यनुज्ञातः स जगाम विहायसं स मुहूर्तं गते तस्मिन्देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यास्त्वविदूरतः स तु तीरं समासाद्य तमसाया मुनिस्तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा न्यस्यतां कलशस्तात दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम् एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत मुनेस्तस्य वल्कलं नियतो गुरोः स शिष्यहस्तादादाय वल्कलं नियतेन्द्रियः विचचारः पश्यंस्तत्सर्वतो विपुलं वनं तस्याभ्यासे तु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रौञ्चयोश्चारुणिः स्वनं तस्मात्तु मिथुनादेकं पुमांसं पापनिश्चयः जगान वैरनिलयो निषादस्तस्य पश्यतः तं शोणितपरीताङ्गं वेष्टमानं महीतले भार्या तु निहतं दृष्ट्वा रुराव करुणां गिरं वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै तदा तु तं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्य कारुण्यं समपद्यत ततः करुणवेदित्वा दधर्मोऽयमिति द्विजः निशाम्य रुदतीं क्रौञ्चीमिदं वचनमब्रवीत् मा निषाद प्रतिष्ठां त्वमगमः शाश्वतीः समाः यत्क्रौञ्चमिथुनादेकमवधीः काममोहितं तस्यैवं ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य शकुनेः किमिदं व्याहृतं मया चिन्तयन् स महाप्राज्ञश्चकार मतिमान् मतिं शिष्यं चैवाब्रवीद्वाक्यमिदं स मुनिपुङ्गवः पादबद्धोऽक्षरसमस्तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमं प्रतिजग्राह संहृष्टस्तस्य तुष्टोऽभवद्गुरुः सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन्नर्धमुपावर्तत वै मुनिः भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् मुनिः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः स प्रविश्याश्रमपदं शिष्येन सह धर्मवित् उपविष्टः कदाश्चान्याश्चकार ध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवं वाल्मीकिरद तं दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिः प्रयतो भूत्वा तस्थौ परमविस्मितः पूजयामास तं देवं पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवच्चैनं पृष्ट्वा नामयमव्ययम् अतोपविश्य भगवानासने परमार्चिते वाल्मीक्ये च ऋषये सन्दिदेशासनं ततः ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यस्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव मुहुः क्रौञ्चीमुपश्लोकमिमं पुनः पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहस्य मुनिपुङ्गवम् श्लोक एव त्वया बद्धो नात्र कार्या विचारणा मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती रामस्य चरितं कृत्स्नं कुरु त्वमृषि सत्तमा धर्मात्मनो गुणवतो लोके रामस्य धीमतः वृत्तं कदय वीरस्य यथा ते नारदाच्छ्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वा रहः तच्चाप्यविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद्रामायण कदा लोकेषु प्रचरिष्यति यावद्रामायण कदा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः स शिष्यो भगवान्मुनिर्विस्मयमाययौ तस्य शिष्यास्ततः सर्वे जगुः श्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणा प्राहुश्च भृशविस्मिताः समाक्षरैश्च तुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद्भूय शोकः श्लोकत्वमागतः तस्य बुद्धिरियं जाता वाल्मीकिर्भावितात्मनः कृत्स्नं रामायणं काव्यमीदृशिः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमै ततः स रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकसतैर्यशस्विनो यशस्करं काव्यमुदारधीर्मुनिः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वदं निशामयध्वम् इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे द्वितीयः सर्गः।